उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः यात इषः शिवतमा शिवम् बभूवते धनुः शिवा शरव्या यात बतया नो रुद्रमृडया याते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तनुवाशन्तमया गिरिशन्ताभिचाकशीः यामिषम् गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रताम् कुरु माहि गुंसेः पुरुषम् जगत् शिवेन वचसा त्वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगत यक्ष्मगुम् सुमना असत् अध्यवोचदधिभक्ता प्रथमो दैव्याभिषक् अहेगश्च सर्वान् जम्भयन् प्रणीतौ मानो महान्तमुतमानो अर्पकम् मान उक्षन्तमुतमान उक्षितम् मानो मदीपितरम् मोदमातरम् प्रियामानस्तर्वो रुद्रवीक्षः मानस्तोकेतनये मान आयुषिमानो घोषमानो अस्मै वीक्षः वीरान्मानो रुद्रभामितो मदीरविष्मन्तो नमसा विधेमते आराते गोप्नौतपूरुषज्ञे क्षेत्रीराय नमस्मै ते अस्तु रक्षा अधिकदेव पूज्यदाचनः सर्वयच्छति बर्हाः सुहिस्तं गङ्गसतं युवानं मृगन्न भीममुखानं राजरित्रे रुद्रस्तमानो अन्यन्ते अस्मन्निव पन्तुसेनाः हरिणो रुद्रस्य हेतिर्प्रणक्तपरिपेशस्य दुर्मते अथो ये अस्य सत्त्वानोऽहं तेभ्यो करं नमः प्रमुञ्च धन्वनस्त्वमुभयोरात्रियोर्द्याम् याश्च ते हस्त इषवः पराता भगवो वप अपतत्यधनुस्त्वगुम् सहस्राक्षशते शुधे निशीर्य शल्यानाम् मुखा शिवो नः सुमना भव विज्यन्धनः कपर्दिनो विशल्यो बाणवागुम् उत अनेशन्नस्येषव आभुरस्य निषङ्गतिः याते हेतिर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान्विश्वतस्त्वमयक्ष्मया परिद्भुजा नमस्ते अस्त्वायुधायानातताय धृष्णवे उभाभ्यामुत ते नमो बाहुभ्याम् तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो य इषुधिस्तवारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशाम् च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः सस्पिञ्जराय द्विषीमते पथीनाम् पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानाम् पतये नमो नमो हरिकेशायोपवीतिने पुष्टानाम् पतये नमो नमो भवस्य हेत्यै जगताम् पतये नमो नमो रुद्राय तताविने क्षेत्राणाम् पतये नमो नमः सोतायाहं जायवनानाम् पतये नमो नमो रोहिताय स्थपतये वृक्षाणाम् पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये मन्त्रपुष्पम् ॐ धाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रतस्य तस्रः तमेवं विद्वानमृतयः भवते नान्यः पन्था अयनाय विद्यते सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवम् विश्वन्नारायणं देवमक्षरं परमं पदम् विश्वतः परमान् नित्यं विश्वन्नारायणगुं हरिम्।